कारणाधिपति पंचक प्रकृति कारण प्रथम मातृका वारणात सुख पारणा मनसि भावयामि परदेवतां मनसि भावयामि परदेवतां पद्मकान्ति पदपाणि पल्लव पयोधरानन सरोरुहां पद्मरागमणिमेखला वलयनीति शोभित नितम्बिनी पद्मसंभव सदा शिवान्तमय पञ्चरत्न परकीर्तिकां पद्मिनीं प्रणवरूपिणीं मनसि भावयामि परदेवतां मनसि भावयामि परदेवतां आगमा प्रणवपीठिका ममलवर्णमङ्गलशरीरिणी आगमामयशोभिनीम् अखिलदेवसारकृतशेखरी मूलमन्त्रमुखमण्डलां मुदितनादबिन्दुनवयौवनां मातृकां त्रिपुरसुन्दरीं मनसि भावयामि परदेवतां मनसि भावयामि परदेवताम् तप्तहारककृतैः स्थालीसहस्रैर्युतं दिव्यानं धृतसूपशाकभरितं चित्रान्नभेदं ददातुदानं मधुशर्करादधियुतं माणिक्यपात्रे सितं माशापूपसहस्रमम्बसफलं नैवेद्यमावेदये माशापूपसहस्रमम्बसफलं नैवेद्यमावेदये जगदिदं माणिक्यत्वं गगनामलिभिः सान्द्रघटितं कीर्तं देहैमं स्मृतिसुते कीर्तयति यः स नीडे यच्छायाचूरणशकलं चन्द्रशकलं धनुः शौनाशीरं किमति न निबध्नाति निशना दुनोतु त्वान्तं नः तुलितदलिदेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वहन्तस्मिन् मन्ये बलमदनवाणी विटपिना नीराजनं बंगारु नीराजनं अम्बतु कर्पूर नीराजनं श्रीसुधा सिंधु मध्ये चंदेडु श्रीमणि द्वीपमंदु चिंतामणि गृहाण अलरारु श्री सदाशिव भामिनिकी आनंद नीराजनं कल्लिकी अनुराग नीराजनं बंगारु नीराजनं अम्बकु कर्पूर नीराजन चंद्र वदना पुरस्तादा
सुते महित महाहवमल्लम तल्लिक वेल्लक वेल्लक भिक्षुरते विरचित वल्लिक वल्लिक गेल्लिक मल्लिक बिल्लिक वर्गभृते कृते कृत पुल्लस मुल्लसितारुण पल्लव तल्लद पल्लविते जय जय हे महिषासुरमर्दिनि रम्यकवर्दिनि शैलसुते ऐतव सुमनस्सु मनस्सु मनोहर कान्तिल सत्कल कान्तियुते सुवरजनी रजनी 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 करवक्र विलास कृते सुनयन वरनयन सुविभ्रमर भ्रमराजमते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते अविरल गण्डक मेदुर केदारापदष्टादश गुणित विद्या तिमिर परिपन्थि स्फुरणया स्फुरन्नानारत्नाभरण परिणतेन्द्रधनुषं तव नित्यं वहति यदतो हारगतिका गरे रेखा शिश्रो गतिगमगीतैकनिपुणे विवाहव्या गुण संख्या प्रतिभुवः विराजन्ते नानाविधा मधुर रागा करभुवां त्रयाणां ब्रह्माणां श्रीनिय हन्तारं मदनस्य नन्दयसि यैरङ्गैरनङ्गोज्ज्वलैः यैभृङ्गावलिनीलकुन्तलभरैर्बध्नासि तस्याशयं तानि मानितवाम्बकोमल तरण्यामोद लीलागृहाण्यामोदाय दशाङ्गं गुग्गुलु घृतैर्धूपैरहं धूपये धूपैरहं धूपये लक्ष्मीमुज्ज्वलयामि रत्ननिवहो भासान्तरे मन्दिरे मालारूपविलम्बितैः मणिमयस्तम्भेषु सम्भावितैः चित्रैर्नाटकपुत्रिका करधृतैर्गौव्यैर्घृतैर्वर्धितैः दिव्यैर्दीपगणैर्धिया गिरिसुते सन्तुष्टये कल्प्यतां दिव्यैर्दीपगणैर्धिया गिरिसुते सन्तुष्टये कल्प्यताम्
చెప్పు బంగారు నీరాజనం అంబకు పూల నీరాజనం నానావిధ మధుర రాగా కరభువా ప్రయాణ గ్రహాణ గిరియమసి మానయివతే గరే రేఖా శిశో గతి గమకవి కైక నిపుణే వివాహ వ్యానద ప్రగుణ గుణ సంఖ్యా ప్రతిభువ